श्री स्वामी समर्थ श्री गुरुदेव दत्त ओम श्री शक्तीदत्ता स्वामी समर्थाय आरोग्य धनसंपदा लाभो नम या मंत्राचे नियमित जप केल्याने भक्तांना मानसिक शांती आत्मविश्वास संकटावर विजय व समृद्धी मिळवता येते विशेषतः अशक्य ही शक्य करतील स्वामी या घोषणेद्वारे भक्तांचे मन धैर्य परिपूर्ण होते व अवघड प्रसंगामध्ये स्वामी समर्थांकडे आश्रय मिळतो या मंत्राच्या नियमित पठणाने आरोग्य मानसिक वाढ वाढीच्या भक्तीला चालना मिळते तसेच या मंत्रामुळे आपल्या जीवनामध्ये भरभरून पैसा येतो चला तर मग या मंत्राच्या पठणाला सुरुवात करूया तत्पूर्वी तुम्ही चॅनलवरती नवीन असाल तर चॅनलला लाईक ला आणि सबस्क्राईब करायला विसरू नका तसेच हा मंत्र शेवटपर्यंत स्कीप न करता पहा दुर्लक्ष करू नका स्वामी कृपा तुम्हाला लाभल्याशिवाय राहणार नाही ओ श्री शक्ती दाता श्री स्वामी समर्थाय आरोग्य धनसंपदा लाभो नम ओ श्री शक्ती दाता श्री स्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा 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 लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ ओक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा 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 लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय श्री आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा आरो लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय श्री श्री आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्री समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समरताय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐक्तिदाता श्रीस्वामी समर्ताय आरोग्यं धनसम्पदा लाभो नमः श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समरताय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय। आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय। आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा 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 लाभो नमः श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा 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 लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामीसमर्ताय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्री समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्री समर्थाय आरोग्यं धनसम्पदा लाभो नमः श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसंपदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः ॐ श्रीशक्तिदाता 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 श्रीस्वामी समर्थाय आरोग्यं धनसम्पदा लाभो नमः